ॐ यत्सोम इति सप्तत्यस्य सूक्तस्य काश्यपोऽसि ऋषिः गायत्री छन्दः सोमः पवमानो देवता ॐ यत्सोमचित्रमुख्यम् दिव्यं पार्थिवं वसु तन्नः पुनान आभार युवं हिस्थस्वर्पति इन्द्रश्च सोमगोपाति ईशानापिप्यतन्धियाः वृषा पुनान आयुषुस्तनयन्नधीबर्हिषि हरिः सन्यो निमासादत अवावशन्तधीतयो वृषभस्याधिरेतासि सूनोर्वत्सस्या मातराः कुविद्वृषण्यन्तेभ्यः पुनानो गर्भामादधात याः शुक्रन्दुहते पयाः उपाशिक्षापतस्तुषोऽभियसमाधेहि शत्रुषु पवामानविदारयम् निशत्रोः सोमवृष्ण्यन्निशुष्मन्निवयस्थिर दूरे वा आसतो अन्ति वा